मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो न चाह्वानं ध्यानं तदपि च न जाने स्तुतिकथाः न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने मातस्त्वदनुसरणं कष्टहरणं विधेरज्ञानेन द्रविणविरहेनालसतया विधेया शक्यत्वात् तव चरणयोर्याच्युतिरभूत् तदेतत्सन्तव्यं सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातर्मातस्तव चरणसेवा न रचित न वा दत्तं देवि मया तथापि त्वं स्नेहं मयि निरुपमं यत्प्रकुरुषे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननि बहवः सन्ति सरलाः परं तेषां मध्ये विरलिविरलोऽहं तव सुतः मदीयोऽयं त्यागः समुचितमिदं नो तव शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्ता देवा विविधपरसेवा कुलतया मया पञ्चाशीतेरधिकमपनीते तु पयसि इदानीं नो मातस्तव यदि कृपा नापि भविता निरालम्बो यामि शरणम् सपाको जल्पको भवती निरातम कोरम को बिहर को, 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 चिंकोटितनक तवा तवापर्णे कर्णे विशति मनुवर्णे फलिद को जानी ते जननी जपनीय जप विधौ चिता भस्लेपो गरलमशनम दिक्पटरो जटाधारी कंटे भुजगपति हारी पशुपति कपाली भूते सो भजति जगतीशक भवति फलमद्याकांक्षा छाप मे न विज्ञापेक्षा शशिमुखी सुखे न पुनः अतस्वाम याचे हम जननम या मम वै रुद्राणी रुद्राणी शिव शिव भवानी जपत नाराजिता विधि ना विविधोपचार किं रोक्षचिन्तनपरैर्नकृतं वचोभिः श्यामे त्वमेव यदि किञ्चनमय्यनाथे तत्से कृपामुचितमम्ब परं तवैव आपत्सुमग्नस्मरणं त्वदीयं करोमि दुर्गे करुणार्णवे शिवे नैतच्चठत्वं ममदापयत्वं क्षुधा तुषार्ता जननीं स्मरन्ति जगदम्ब विचित्रमन्त्र किं परिपूर्णा करुणास्ति चेन्मयि अपराध न माता समुपेक्षते सुतं मत्समः पातकी नास्ति पापघ्ने त्वत्समानैः सुतं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु पातय वा पाताले स्थापय वा सकलोकसाम्राज्ये मातस्वचरणयुगलं नाहं चामि नैवं चामि कदम्ब विश्वपालिनी माता की जय